Om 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 Namo भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ओम श्रीम ह्रीम सरस्वती नमः ओम श्रीम ह्रीम सरस्वती नमः हरि ओम तत्सत श्री गुरुभ्यो नमः हरि ओम एवरीवन एंड वेलकम टू अनदर सेशन ऑफ गीता योगा ಇವತ್ತು ಒಂದು ಪಾಯಿಂಟ್ ಮೂರು ಸೊನ್ನೆ ಇಂದ ಒಂದು ಪಾಯಿಂಟ್ ಮೂರು ಎರಡು ತನಕ ನಾವು ಅಭ್ಯಾಸ ಮಾಡೋಣ ಆ್ಯಸ್ ನಿಮಗೆ ಪದ್ಮಾಜಿ ಪದ್ಮಾಜಿಯವ್ರ ವಾಯ್ಸ್ ಕಿಳಿಸುತ್ತೆ ದೆನ್ ಯು ವಿಲ್ ಬಿ ಹಿಯರಿಂಗ್ ಮೀ ರಿಪೀಟ್ ಯು ಆಲ್ಸೋ ಪ್ಲೀಸ್ ರಿಪೀಟ್ ಆ್ಯಂಡ್ ಇಫ್ ಯು ವೆನಿ ಕ್ವಶನ್ಸ್ ಆರ್ ನೀಡ್ ಎನಿ ಹೆಲ್ಪ್ ಪ್ಲೀಸ್ ಸ್ಟೇ ಬ್ಯಾಕ್ ಆಫ್ಟರ್ ದ ಸೆಷನ್ ವಿ ಕ್ಯಾನ್ ಹೆಲ್ಪ್ ಯು ದಟ್ ಆಸ್ ಬಿಗಿನ್ गांडीवम गांडीवम श्रमसते श्रमसते हस्तात हस्तात त्वक त्वक च च, च एव एव परिदह्यते परिदह्यते न न च च, च शक्नोमि शक्नोमि अवस्थातुम् अवस्थातुं भ्रमति भ्रमति इव इव च च मे मे मनः मनः गाण्डीवं हस्तात् गाण्डीवं गाण्डीवंस्रंसते स्तात् परिदह्यते त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः भ्रमतीव च मे मनः गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वक्च्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः न च

गाण्डीवं श्रमसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतिवचमे मनः my bow the gandiva is slipping from my hand and my skin is burning all over my mind is in quandary ಕೈಯಿಂದ ಜಾರಿ ಬೀಳುತ್ತಿದೆ ಮತ್ತು ನನ್ನ ಚರ್ಮವು ಉರಿಯುತ್ತಿದೆ ನನ್ನ ಮನಸ್ಸು ಇಕ್ಕಟ್ಟಿನಲ್ಲಿದೆ ಮತ್ತು ಗೊಂದಲದಲ್ಲಿ ಸುಳಿದಾಡುತ್ತಿದೆ निमित्तानि च च पश्यामि पश्यामि विपरीतानि विपरीतानि केशव केशव न न च च श्रेयः श्रेयः अनुपश्यामि अनुपश्यामि हत्वा हत्वा स्व स्व जनम जनम आहवे आहवे निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशवा विपरीतानि केशवा न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे निमित्तानि च पश्यामि विपरीतानि केशव

तानि च पश्यामि विपरीतानि केशव न च श्रेयो पश्यामि हत्वा स्वजनमाहवे निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नु पश्यामि हत्वा I am unable to hold myself steady any longer. O Keshava, I only see omens of misfortune. I do not foresee how any good can come from killing my own kinsmen in this battle. Let us also understand the meaning of Keshava. Keshava is one who killed Keshi Rakshasa. ನಾನು ಸ್ಥಿರವಾಗಿ ಇರಲು ಸಾಧ್ಯವಾಗುತ್ತಿಲ್ಲ ಓ ಕೇಶವ ನನಗೆ ದುರದೃಷ್ಟದ ಶಕುನಗಳು ಮಾತ್ರ ಕಾಣುತ್ತಿವೆ ಈ ಯುದ್ಧದಲ್ಲಿ ನನ್ನ ಸ್ವಂತ ಬಂಧುಗಳನ್ನು ಕೊಳ್ಳುವುದರಿಂದ ಏನು ಒಳಿತಾಗುವುದು ಎಂದು ನನಗೆ ಕಾಣುತ್ತಿಲ್ಲ ಇಲ್ಲಿ ಕೇಶವ ಅಂದರೆ ಕೇಶಿ ರಾಕ್ಷಸನನ್ನು ಕೊಂದವನು ಎಂದು न न कांक्षे कांक्षे विजयम विजयम कृष्ण कृष्ण न न च च राज्यम राज्यम सुखानि सुखानि च च किम किम नह नह राज्येन राज्येन गोविंद गोविंद किम किम भोगैहि भोगैहि जीवितेन जीवितेन वा वा न कांक्षे विजयं कृष्ण न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च न राज्येन गोविन्द किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं नो राज्येण गोविन्द किं भोगैर्जीवितेन वा न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖానిచ కిమ్నో రాజ్యేన గోవింద కిం భోగైర్ జీవితేనవ ఓ కృష్ణ ఐ డో నాట్ డిజైర్ విక్టరీ కింగ్డమ్ ఆర్ ద హ్యాపీనెస్ కమింగ్ ఫ్రమ్ ఇట్ ఓ కృష్ణ ನಾನು ವಿಜಯವನ್ನಾಗಲಿ ರಾಜ್ಯವನ್ನಾಗಲಿ ಅಥವಾ ಅದರಿಂದ ಬರುವ ಸುಖವನ್ನಾಗಲಿ ಅಪೇಕ್ಷಿಸುವುದಿಲ್ಲ ಮಾ ಸದ್ಗಮಯ तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्तिः शान्ति मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ॐ तत्सत् श्रीगुरुभ्यो नमः सर्वम श्री कृष्णार्पणमस्तु थैंक यू एवरीवन फॉर जॉइनिंग टुडे हरि ओम हेलो धन्यवाद हरि ओम हरि